कृष्ण वृंदावनम वृंदावनम इत्युक्ते वैकिं कृष्णः मनसि कृष्णः एव आगच्छति बालकृष्णः बालकृष्णः किं करोति प्रतिदिनम् तस्य इच्छा वस्तु किम् नवनीतम् एव तस्य इच्छा वस्तु यत्र कुत्रापि नवनीतं पश्यति चेत् चोरयति खादति स्वयं खादति वा स्वयं
जायत अश्युत यशोदे मम गृहम् आगत्य नमनीतं पूर्णतया सह खादितवान् वितरणम् अपि कृतवान् अश्युत भवत्याः पुत्रः कीदृशः इति कोपेन वदति यशोदा मातुः तस्याः मनसि कोपः सा अपि किं करोति कृष्णं गृह्णाति सम्यक् कीदृशं करोति वा करोति वा पुनः चोरयति वा इति ताडयति सम्यक् ताडयति कृष्णः मनसि चित्तं मित्रद्रोहिणी सा इति चिन्तयित्वा घण्टायाः समीपं गच्छति घण्टे अहं किम् उक्तवान् मौनं भव इति अहम् उक्तवान् शब्दं न करोति इति उक्तवान् किमर्थं भवती शब्दं कृतवती इति पृच्छति घण्टा तदा वदति हे कृष्ण मम दोषः कुत्र स्वधर्मः इति एकः विषयः अस्ति भवान् इदं जानाति वा भवान् सम्यक् जानाति एकैकस्य स्वधर्मः इति अस्ति भवान् उक्तवान् तूष्णीं भव इति यावत् पर्यन्तं भवान् वितरणं कृतवान् तावत् पर्यन्तं अहं भूमिनैव स्थितवती किन्तु यदा भवान् साक्षात् भगवान् यदा भगवान् भगवान् खादति निवेदनं भवति निवेदनसमये घण्टानादं मम स्वधर्मः किल तदर्थमेव अहं शब्दं कृतवती इति सा उक्तवती कृष्णस्य मनसि अपि इदानीं दुःखं नष्टं भवति सः अपि हसति सन्तोषेण हसति गच्छति कथा सम्यक् अस्ति वा कथा